याचना सन्तोषस्य रागिणी गौवाडिया अहमदाबाद। एकदा कश्चन भक्तः भगवन्तं विष्णुं स्मरन् तपः अकरत्। बहुभ्यः वर्षेभ्यः अनन्तरं विष्णुः तस्य विषये प्रसन्नः भूत्वा प्रत्यक्षीभूय अवदत्, हः भक्त, प्रसन्नस्मि। अहं तुभ्यं त्रीन् वरान् दातुम् अर्हामि। वद, किम् इच्छसि इति। भक्तः अतीव प्रसन्नः जातः। विना विलम्बं सः उक्तवान्, मम प्रथमा प्रार्थना अस्ति मम पत्न्याः मृत्युः भवतु इति, यतः अहं सुन्दरीं काञ्चित् वरितुम् इच्छामि इति। क्षणाभ्यन्तरे तस्य पत्नी मृता एव। तस्याः अन्त्यसंस्कारावसरे सुहृदः बन्धुजनाः च श्मशाने सम्मिलिताः। ते सर्वे तस्य पत्न्याः गुणगानं कृतवन्तः। एतत् श्रुतवतः भक्तस्य मनसि शोकः उत्पन्नः। सः अचिन्तयत्, ओहो, मया त्वरा कृता। इदानीम् ईदृशीं गुणवतीं पत्नीम् अहं कुतः प्राप्स्यामि इति। एवं विचार्य सः पुनः भगवन्तं प्रार्थयत, हे प्रभो, कृपया मम पत्नी पुनः जीविता भवतु इति। ततः सः अनुक्षणं पत्नीं प्राप्तवान्। अधुना तस्य समीपे एकः एव वरः अवशिष्टः आसीत्। सः चिन्तितवान्, अद्य आरभ्य मया शीघ्रता न करणीया। अहं यथा इच्छामि तथा बहुधा विचिन्त्य मया वरः याचनीयः। इदानीम् एकामपि क्षतिं न करिष्यामि। सः बहुधा चिन्तितवान्, किन्तु कः वरः याचनीयः इति निश्चयं कर्तुं सः न शक्तवान्। केचन सुहृदः सूचितवन्तः यत् त्वम् अमरत्वं याचस्व इति। सः अचिन्तयत्, यदि आरोग्यं सम्यक् न स्यात् तर्हि अमरत्वेन कः लाभः। धनं याचितुं तु शक्येत, किन्तु यदि मित्राणि न स्युः तर्हि धनेन किम्। एवं चिन्तयतः तस्य बहूनि वर्षाणि व्यतीतानि। तथापि सः निश्चयं कर्तुं न शक्तवान्। प्रतिदिनं सः चिन्तनं करोति स्म, किं करवाणि। जीवनं याचेय उत स्वास्थ्यं याचेय, धनं याचेय उत आधिपत्यं याचेय, कीर्तिम् उत स्नेहं याचेय इति। अन्ततो गत्वा सः देवमेव अपृच्छत्, हे भगवन्, किं याचे इति। मम मनसि द्वन्द्वम् अस्ति, भवन्तम् एव शरणं गच्छामि। एतस्य द्वन्द्वस्य उत्तरं भवता एव दातव्यम् इति। विष्णुः भक्तस्य द्वन्द्वं ज्ञात्वा अहसत्। तेन उक्तं, शृणु भक्त, विश्वे यदि बहुमूल्यं किमपि स्यात् तर्हि स तु सन्तोषभावः एकः एव। अतः सन्तोषं याचस्व। यदि मनसि सन्तोषः स्यात् तर्हि सदैव सुखं प्राप्स्यसि इति।